ఓం గం గణాధిపతయే నమ గణాలకు ఆధిపత్య పీఠాన్ని అధిరోహించిన గణనాధునికి నమస్కరిస్తూ భాద్రపద శుద్ధ చవితి తిథి సందర్భంగా అందరికీ వినాయక చవితి శుభాకాంక్షలు నిత్య పూజల్లో ప్రథమ పూజ్యుడు ఈ గణాధిపతి మనం తలచిన కార్యక్రమాలు సవ్యంగా జరగాలని ఎటువంటి విఘ్నములు కలుగకుండా ప్రతినిత్యం అన్ని రకాల పూజలకు ముందుగా గణపతి పూజ చేసుకుంటూ ఉంటాము అటువంటి వినాయకుని అష్టోత్తర శతనామావళి ప్రతిరోజు వినండి తద్వారా శివ పార్వతుల ప్రియపుత్రుని ఆశీస్సులు పొందండి ఓం సుముఖాయ నమ ఏకదంతాయ నమ కపిలాయ నమః గజకర్ణకాయ నమ లంబోదరాయ నమ వికటాయ నమ విఘ్నరాజాయ నమ గణాధిపాయ ధూమ్రకేతవే నమ గణాధ్యక్షాయ నమ పాలచంద్రాయ నమ గజాననాయ నమ వక్రతుండాయ నమ శ శూర్పకర్ణయ నమ హేరంబాయ నమ స్కందపూర్వజాయ నమ గంగిపత ॐ त्रिविघ्नेश्वराष्टोत्रसतनामावलिः ॐ गजाननाय नमः ॐ गणाध्यक्षाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ द्वैमातुराय नमः ॐ द्विमुखाय नमः ॐ प्रमुखाय नमः ॐ सुमुखाय नमः ॐ कृतिने नमः ॐ सुप्रदीपाय नमः ॐ सुखनिदये नमः ॐ सुराध्यक्षाय नमः ॐ सुरारिघ्नाय नमः ॐ महागणपतये नमः ॐ मान्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजठराय नमः ॐ ह्रस्वग्रीवाय नमः ॐ महोदराय नमः ॐ मदुत्कटाय नमः ॐ महावीराय नमः ॐ मन्त्रिणे नमः ॐ मङ्गलस्वरूपाय नमः ॐ प्रमदाय नमः ॐ प्रथमाय नमः ॐ प्राज्ञाय नमः ॐ विघ्नकर्त्रे नमः ॐ विघ्नहन्त्रे नमः ॐ विश्वनेत्रे नमः ॐ विराट्पतये नमः ॐ श्रीपतये नमः ॐ वाक्पतये नमः ॐ शृङ्गारिणे नमः श्रितवत्सलाय नमः ॐ शिवप्रियाय नमः ॐ शीघ्रकारिणे नमः ॐ शाश्वताय नमः ॐ भवाय नमः ॐ बलोत्थिताय नमः ॐ भवात्मजाय नमः ॐ पुराणपुरुषाय नमः ॐ पुष्णे नमः पुष्करोक्षिप्तवारिणे नमः ॐ अग्रगण्याय नमः ॐ अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ मन्त्रकृते नमः ॐ चामीकरप्रभाय नमः ॐ सर्वाय नमः ॐ सर्वोपास्याय नमः ॐ सर्वकर्त्रे नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः ॐ प्रभवे नमः ॐ कुमारगुरवे नमः अक्षोभ्याय नमः ॐ कुञ्जरासुरभञ्जनाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ कान्तिमते नमः ॐ दृतिमते नमः ॐ कामिने नमः ॐ कपित्तवनप्रियाय नमः ब्रह्मचारिणे नमः ॐ ब्रह्मरूपिणे नमः ॐ ब्रह्मविद्यादिदानभुवे नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जितमन्मथाय नमः ॐ ऐश्वर्यकारणाय नमः ॐ ्यायसे नमः ॐ यक्षकिन्नरसेविताय नमः ॐ गङ्गासुताय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ वटवे नमः ॐ अभीष्टवरदायिने नमः ॐ ज्योतिषे नमः ॐ भक्तनिधये नमः ॐ भावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अव्यक्ताय नमः ॐ अप्राकृतपराक्रमाय नमः ॐ सत्यधर्मिणे नमः ॐ शक्यय नमः ॐ सरसाम्बुनिधये नमः ॐ महेशाय नमः ॐ दिव्याङ्गाय नमः ॐ मणिकिङ्किणिमेखलाय नमः ॐ समस्तदेवतामूर्तये नमः ॐ सहिष्णवे नमः ॐ सततोत्थिताय नमः ॐ विज्ञान्तकारिणे नमः दृशे नमः ॐ विश्वरक्षाकृते नमः ॐ कल्याणगुरवे नमः ॐ उन्मत्तवेषाय नमः ॐ अपराजिताय नमः ॐ समस्तजगदाधाराय नमः ॐ सर्वैश्वर्यप्रदाय नमः प्रभवे नमः ॐ श्रीविघ्नेश्वराय नमः ॐ श्रीविघ्नेश्वराय अष्टोत्तरशतनामावलिः समाप्तम्